अस्तु। प्रवीण महोदय आरम्भं करोतु। ओके महोदय। पठामि। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। दीपिका भगिनी भवती वक्तुं शक्यते वा? आं महोदय। हम्म। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। Do you want me to continue, महोदय? Alternate, let's do alternate. ओके। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये, वन्दे संस्कृतमातरम्। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणनुकुर्याम विश्वं शान्तिसमन्वितम्। अस्तु। What we will do is we will do the प्रार्थना श्लोकात् आरभ्य केवलं श्लोकान् पठामः। विवरणं किमपि न भवति चतुर्थी तत्पुरुष पर्यन्तं। भगिनी भवती एव आरम्भं करोतु। भूनायकं वा धननायकं वा? भूनायकं वा धननायकं वा भजन् भुवं वा धनमेति लोके तद्विघ्ननाथं न भजामि किन्तु सहस्रशास्त्रम्। इज इट शास्त्रम और शास्त्रम महोदय? सहस्रशः तं प्रणमामि ओ नित्यं। सहस्रशः करेक्ट। तम् इति हम्म अस्ति। अतः हम्म अ, हम्म विसर्गसन्धिः। हम्म हम्म। सहस्रशः तं प्रणमामि नित्यं। हम्म। प्रणमामि नित्यं। अतः एनीवन वांट टू एक्सप्लेन क्विकली इंग्लिश और अर्थः ज्ञायते खलु? हम्म। सो इफ यदि आई वयं भूनायकं भू भूमि यस्य समीपे अस्ति तं वा, धनं यस्य समीपे अस्ति तं वा यदि वयं भजामः, ते तथा तदा अस्माकं कृते भुवं नो चेत् धनं प्राप्नुमः वयं। तथा एव विघ्ननायकं यदि वयं भजामश्चेत् तद् तद् विघ्ननाथं न भजामि। किमर्थम् इत्युक्ते विघ्नम् एव ददाति इति आम् चिन्तयित्वा आम् सहस्रस्तं प्रणमामि नित्यं। नित्यं। सहस्रशः इत्युक्ते सहस्र वारं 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 प्रणमामि अहं, तं नित्यं प्रणमामि, प्रणमामि इति नित्यं प्रणमामि। अर्थः। अस्तु। निन्दास्तुतिः इति उच्यते। निन्दा निन्दास्तु निन्दास्तुतिः। निन्दा अपि आमां स्तुतिः निन्दा अपि कुर्वन् एव स्तुतिं करोति। करोति। हम्म, अस्तु। धन्यवादः। महोदय भवान् पठतु। श्रीमत्पाणिनि। श्रीमत्पाणिनिस्तोत्राणि समालोच्य यथामति बालव्युत्पत् बाल बालव्युत्पत्तये कुर्मः पत्तये कुर्मः बालव्युत्पत्तये कुर्मः समासकुसुमावलिम् इति अस्ति। बालव्युत्पत्तये कर्मः कुर्मः कुर्मः समासकुस् कुर्मः कुर्मः समासकुसुमावलि कुसुमावलिम् इति। सरल संस्कृते प्रयत्नं करोतु। श्रीमत् पाणिनिसूत्राणि ओके। समालोच्य यथा सम्यक् सम्यक् विचार्य आलोच्य यथाशक्ति विचार्य बालव्युत्पत्तये कुर्मः। बालव्युत्पत्तये इत्युक्ते ओके। बालानाम् षष्ठी अभ्यासार्थं। तत्पुरुषः वा महोदय? आम् आम् महोदय। बालानां व्युत्पत्ति इत्युक्ते ट्रेनिङ्ग् इति, ओके अभ्यासः। बालानाम् कुर्मः। अभ्यासार्थं समासकुसुमावलिम् इति पुस्तकं रचयन् अस्मि इति तस्य पुस्तकस्य उद्देश्यं किम् इति वदति।
एतदेव अस्माकं प्रति पुस्तके शास्त्रेषु प्रतिपुस्तके एवमेव भवति। तथैव साधनचतुष्टयम् इति वदन्ति। चतुष्टयम् इत्युक्ते किमर्थं, लाभः कः, एतत् सर्वं एकस्मिन्नेव श्लोके आदौ एव वदन्ति। मङ्गलाचरणं साधनचतुष्टयमिति। अस्तु, इदानीं तत्पुरुषस्य लक्षणं वदति। तत्पुरुषः अष्टविधः अभूत्। प्रथमादि नैः कृतैः भेदैः उत्तरपदजनित अर्थः मुख्यः तत्र इति पण्डितैः ख्यातः इति। तत्पुरुषोऽष्टविधो भूत् प्रथमादिनैकृतैर्भेदैः उत्तरपदजनितार्थः मुख्यस्तत्रेति पण्डितैः ख्यातः। इत्युक्ते तत्पुरुषः अष्टविधः अस्ति। प्रथमादि सप्त विभक्तिपर्यन्तं सप्त तत्पुरुषसमासाः सन्ति। अन्यच्च नै तत्पुरुष इति अन्यः एकं समासः अस्ति, तदपि तत्पुरुष समासे अन्तर्भागः इति। उत्तरपदजनित अर्थस्य प्राधान्यं भवति इति तस्य लक्षणम्। अस्तु, अमृतं यो पिबद्दैत्यस्तं वैकुण्ठो द्विधाच्छिनत् राहुरुत्तरकायोऽस्य पूर्वकायो भवध्वजः। उत्तरः कायस्य उत्तरकायः, पूर्वः कायस्य पूर्वकायः, अर्धं पिप्पल्याः अर्धपिप्पली। यथा अहं वदामि तथा एव बालानां पाठः भवति। ते द्विवारं वदति, अतः प्रतिदिनं रटनं बालानां कृते। अर्थः ज्ञायते। अमृत वितरणसमये विष्णुः चक्रायुधेन राक्षसं द्विधा कृतवान्। पूर्वकायः इत्युक्ते अप्पर् बाडी बिकेम् राहुः उत्तरकायः, लोयर बॉडी बिकेम राहु, उत्तरकाय बिकेम केतु. केतु इज आल्सो केतनम् इत्युक्ते फ्लैग इति वदामः, ध्वजः तदेव। अस्तु, अर्धं पिप्पल्याः इति अन्य उदाहरणः। अर्धपिप्पली सामान्यतया संस्कृते प्रथमा तत्पुरुष समासे विरलः नास्ति. Most of the times we don't come across this that much. दुःखातीतो भवत्येव यदि कृष्णश्रितो जनः अथवान्न बुभुक्षुः सन्मुहूर्तः सुखमश्नुते। दुःखमतीतः दुःखातीतः कृष्णं श्रितः कृष्णश्रितः अन्नं बुभुक्षुः अन्न बुभुक्षुः मुहूर्तं सुखं मुहूर्तसुखं खट्वाम् आरूढः खट्वारूढः। यदि जनः श्रीकृष्णम् आश्रयति सः यः जनः श्रीकृष्णम् आश्रयति सः जनः दुःख संसारदुःखात् अतीतः भवति। नो चेत् मुहूर्तसुखं प्राप्य बुभुक्षया दुःखितः भवति। क्षणभङ्गुरं सुखम् एव शाश्वतसुखं न प्राप्नोति यदि देवं न आश्रयति चेत् इति अर्थः। किन्तु अस्मिन् श्लोके दुःखमतीतः दुःखातीतः कृष्णं श्रितः कृष्णश्रितः अन्नं बुभुक्षुः अन्नबुभुक्षुः मुहूर्तं सुखं मुहूर्तसुखं खट्वामारूढः खट्वारूढः इति द्वितीया तत्पुरुष समासस्य उदाहरणश्लोकम्। अस्तु महोदय, एकः प्रश्नः। आ, किमर्थमत्र दुःखम् दुःखम् अतीतः दुःखात् इति दुःखात् अतीतः न वा? न दुःखात् इति न, दुःखम् अतीतः एव अस्ति। दुःखात् इति पञ्चमी तत्पुरुष साधारणतया अत्र शक्यते, विग्रहवाक्यं शक्यते, किन्तु पञ्चमी अद्य पश्यामः
भय भीत शब्देषु एव पञ्चमी पता इत्यादि धातूनाम् एव क्रियते साधारणतया। तदेव शोभा भगिन्या विवृतम् एतत् सर्वं, किन्तु अस्माकं उदाहरण स्मर्यते तदपि शुद्धं वा इति मम प्रश्नः। आमां शक्यते, तदपि शक्यते एव, दोषः नास्ति। खट्वम् इत्युक्ते काट् इति, बेड्। यः जनः मञ्चे उपरि तिष्ठति सः खट्वारूढः भवति, तदेव। अन्य पदानि सरलानि एव। अत्र तृतीया तत्पुरुषस्य उदाहरणश्लोकः एवमस्ति। मासावरस्त्वं खलु मासपूर्वः त्वहन्तु विद्यानिपुणो नितान्तम् इति वसंसद्यपि बाणवानां परस्परं वाक्कलहो बभूव इति। अत्र वाक्कलहः प्रचलन् आसीत्। कुत्र इत्युक्ते बाडबानां संसदि। बाडबाः इत्युक्ते ब्राह्मणबालकानां संसदि, विद्यालये, गुरुकुले एकः स्पर्धा प्रचलन् अस्ति। कीदृश स्पर्धा? शारीरिककलहः नास्ति, वाक्कलहः इति। एकः वदति अहम् अत्र अस्ति मासेन अवरः, भवान् मासेन अवरः, भवान् मम जूनियर् अस्ति इति रैगिंग करोति। मासेन पूर्वः अहं भवतः मासेन पूर्वः अस्मि इति, अहं सीनियर् अस्मि, भवान् जूनियर् अस्ति, अहं विद्यानिपुणः इति। यत् रैगिंग इति यद् वदामः तद् गुरुकुले अपि आसीत् स्यात्। वाचाकलहः वाक्कलहः, पित्रा सदृशः पितृसदृशः, शस्त्रेण हतः शस्त्रहतः, लोकेन पूजितः लोकपूजितः, ज्ञानेन हिनः ज्ञानहीनः, दारुणाशिल्पं दारुशिल्पं, दधिना ओदनं दध्योदनं, सुवर्णेन हारः सुवर्णहारः, आचारेण श्लक्ष्णः आचारश्लक्ष्णः इति उदाहरणानि समासकुसुमावल्यां स्वीकृत उदाहरणानि, किन्तु उदाहरणश्लोकः एवमेव। अस्तु, चतुर्थमपि कृतं स्यात्। गृहीभूतबलिं दत्ते गोसुखं तु कृषीवलः, दत्ते अष्टायुपदारु कुण्डलाष्टापदं बुधः इति। गृही गृहस्थः भूतबलिं दत्ते ददाति, कृषीवलः इत्युक्ते कर्षकः गवे सुखं गोसुखं दत्ते ददाति, यूपदारुः यष्ट्या दत्ते, यूपदारु यष्ट्या यूपदारुः दत्ते। अपि च बुधः कुण्डलाष्टापदं दत्ते इति अर्थः। समरी अतः अस्ति। अत्र चतुर्थी तत्पुरुषसमासपदानि भूतेभ्यो बलिः भूतबलिः, गोभ्यः सुखं गोसुखं, यूपाय दारु यूपदारु, कुण्डलाय हिरण्यं हिरण्यम् अष्टापदं समानमेव, कुण्डलाय अष्टापदं कुण्डलाष्टापदमिति उदाहरण विग्रहवाक्यानि। अस्तु, अद्यतन विषयः अत्र पञ्चमी आरभ्य अद्य क्रियते। Mahodaya, one question. Can you please explain that fourth Chaturthi Vibhakti Yeah. shloka? Shloka is Gruhi Bhutabalim Datte. Gruhasthaha kim karoti? Swayam पचन ओदनं स्वयं साक्षात् न खादति। आदौ भूतेभ्यः
बलिं ददाति। किञ्चित् मुष्टिमात्रम् अन्नं स्वीकृत्य बहिः स्थापयति, पिपीलिकानां कृते वा पक्षिणः कृते वा। एतत् सर्वम् आदौ निवेदनं करोति देवस्य पुरतः, अनन्तरम् एकं मुष्टिमात्रम् अन्नं स्वीकृत्य बहिः स्थापयति गृह तदेव भूतबलिः इति। अनन्तरम् इतोपि एकभागम् अतिथेभ्यः कृते ददाति। अनन्तरं भार्यापुत्राणाम् अन्ते गृहस्वामी खादति। तदेव तदेव भूतबलिः। कृषिवलः इत्युक्ते कर्षकः। सः किं करोति? तस्य समीपे गोसम्पदा अस्ति, अतः सः गोसुखं ददाति इत्युक्ते for cows he gives the fodder and all that, right? He takes care of his cattle first. For karshaka that is far more important, right? Similarly, yashti, yaha yashting karoti, the person who does Swamayaji or anyone who does yajnas on regular basis, what does he do? He collects this wood and keeps it wherever a yajna is done, you keep a upadaru. Basically a stick, something like a dhvajastambha, you keep it in front of the yajna mandapa, and there is a whole one brahmana dedicated to Upadaru, like what is the what type of wood that need to be used for what type of yajna, and all that prayoga is there. But essentially the wood is symbolic to the gates to the heaven. Okay. And also another idea of that Yupadaru is to make sure that everybody knows, in the town knows, that there is a yajna being done at this place. Even just passerby can recognize a yajna being done at that place. Raghuvamsha has a good description of that. Okay. And Kundala Ashtapadam Buddha, a scholar is judged by his dress and the type of earrings he wears. And if somebody is wearing wearing golden earrings studded with diamonds, he is definitely rich and famous. So basically, he wanted to come up with the example pada there. Udaharana padam kundalaya ashtapadam kundalaya hiranyam इति दत्ते इति क्रियापदं सर्वत्र. धन्यवादः महोदय, एतस्य अन्वयरचने खलु प्रथमा मुख्य आम्, आम्, क्रियापदं नास्ति खलु? दत्ते तु मुख्य ददाति क्रियापदं न खलु? न एतत् सतिसप्तमी अस्ति खलु? न न न न दत्ते वा? ददाति दत्ते इति समानमेव वाक्यद्वयमस्ति, किन्तु पङ्क्तिद्वय वाक्यचतुष्टयम् अस्ति. गृही भूतबलिं दत्ते इति क्रियापदमेव. कीदृशः तिङन्तम् एतत्? तत् सम्यक् न जानामि. ददाति इति अर्थे एव द्रष्टव्यं महोदय. सतिसप्तमी न वा? सतिसप्तमी न, सतिसप्तमी न. किम् इत्युक्ते सतिसप्तमी कृते क्रियापदद्वयम् आवश्यकं खलु. अत्र नास्ति, अत्र नास्ति, सप्तमी नास्ति. न न न ददाति दत्ते इत्युक्ते ददाति इत्यर्थे एव, किन्तु अहं सम्यक् न जानामि. अस्तु महोदय, धन्यवादः। वाक्यचतुष्टयम् अस्ति, क्रियापदद्वयं, किन्तु दत्ते इति गृही भूतबलिं दत्ते, कृषीवलः तु गोसुखं दत्ते, यष्ट्या यूपदारु दत्ते, बुधः कुण्डलाय अष्टापदं दत्ते इति वाक्यचतुष्टयम् अस्ति. तावदेव. अस्तु महोदय, धन्यवादः। अत्र आरभ्य अद्यतन नूतनविषयः. भगिनी द्विवारं पादशः वदतु. पूर्वं चोरभयं प्राप्य, पूर्वं चोरभयं प्राप्य, पूर्वं चोरभयं प्राप्य, व्याघ्रभीतस्ततः परम्,
व्याघ्रभीतस्ततः परम् व्याघ्रभीतस्ततः परम् पूर्वं चोरभयं प्राप्य व्याघ्रभीतस्ततः परम् पूर्वं चोरभयं प्राप्य व्याघ्रभीतस्ततः परम् पूर्वं चोरभयं प्राप्य व्याघ्रभीतस्ततः परम् सुखापेतो जनः सम्यक् सुखापेतो जनः सम्यक् सुखापेतो जनः सम्यक् अरण्ये निवसेत् कथम् अरण्ये निवसेत् कथम् अरण्ये निवसेत् कथम् सुखापेतो जनः सम्यगरण्ये निवसेत् कथम् सुखापेतो जनः सम्यक् अरण्ये निवसेत् कथम् सुखापे गकारादेशः भवति ककारः अकारः गकारः भवति जनः सम्यगरण्ये निवसेत् कथं मिलित्वा वदामः चेत् ओके आम् सुखापेतो जनः सम्यक् अरण्ये निवसेत् कथम् सुखापेतो जनः सम्यक् अरण्ये निवसेत् कथम् पूर्वं चोरभयं प्राप्य व्याघ्रभीतस्ततः परं सुखापेतो जनः सम्यगरण्ये निवसेत् कथम् पूर्वं चोरभयं प्राप्य व्याघ्रभीतस्ततः परम् वन सेकंड महोदय सुखापेतो जनः सम्यक् अरण्ये निवसेत् सुखापेतो जनः सम्यक् अरण्ये निवसेत् कथम् पूर्वं चोरभयं प्राप्य व्याघ्रभीतस्ततः परम् सुखापेतो जनः सम्यक् अरण्ये निवसेत् कथम् अस्तु एकः गृहस्थः स्यात् तात्कालिक वैराग्यं प्राप्य अहम् अरण्यं गच्छामि इति चिन्तितवान् सः अरण्यं गतवान् आदौ किम् अभवत् चोरात् भीतः चोराः आगच्छन्ति यत्किमपि धनं मत्सकाशे अस्ति तद् ते हरन्ति इति अनन्तरं सायङ्कालः अभवत् किमपि व्याघ्रः वा सिंहः वा आगच्छति मां खादति इति पुनः भीतः भविष्यति अतः एतादृश सुख जनः यः जनः सुखं सर्वदा इच्छति तादृशजनः अरण्ये कथं निवसति इति पृच्छति तादृशजनाः अरण्ये निवसितुं नार्हन्ति इति भावः किन्तु अत्र तदेव अर्थः पूर्वं चोरभयं प्राप्य व्याघ्रभीता ततः परं सुखापेतो जनः सम्यगरण्ये निवसेत् कथमिति कथं जनः निवसेत् सम्यक् अरण्ये यदि सुखापेतः आदौ पूर्वं चोरभयं प्राप्य अनन्तरं व्याघ्रभीतः कथं निवसेत् न शक्यते इति अत्र भयभीत विमुक्त इत्यादि शब्दानां कृते पञ्चमी एव भवति उदाहरणवाक्यानि चोराद्भयं चोरभयं पठतु भगिनि यथा चोराद्भयं चोरभयं तथा पठितव्यम् चोरात् भयं चोरभयं व्याघ्रात् भीतः व्याघ्रभीतः सुखात् अपेतः सुखापेतः वृक्षात् पतितः वृक्षातीत वृक्षतती क्षम्यतां वृक्षतती पतितः क्षम्यतां ओ ओके मम वृक्षपतितः ओके अत्र दोषः टैपो टैपो पा इति क्षम्यतां वृक्षात् पतितः वृक्षपतितः बन्धात् विमुक्तः बन्धविमुक्तः बन्धात् विमुक्तः बन्धविमुक्तः कल्पनाद् अपोढः कल्पनापोढः
What does that mean, Mahodaya? मिस्लेड् बै Mislead. फिक्षन् कल्पना इत्युक्ते यत् मिथ्या यत् कल्पना एव अस्ति तत् साक्षात् निजत्वं नास्ति इति तेन अपोढः अपोह इति वदामः तेलुगु भाषायां तदेव Correct. Apoha. कल्पना अपोढ दूराद् कल्पनाद् अपोढः कल्पना बोधः दूराद् आगतः दूरागतः पदाद् भ्रष्टः पदभ्रष्टः करात् स्रस्तं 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 करात् स्रस्तं करस्रस्थं. What is स्रस्तं, Mahodaya? स्रस्तं is स्खलितं स्रस्तं Slipping. स्लिपिंग करास्रस्तं करस्रस्तम् आकाशाद् गलितं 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 और गलितं एनीथिंग ओके आकाश गलितं आकाशाद् गलितम् आकाशगलितम् आकाशगलितं आकाशगलितं रण रणात् पलायितः रणपलायितः प्रवासात् निवृत्तः प्रवासनिवृत्तः भवनात् निष्क्रान्तः भवननिष्क्रान्तः भवननिष्क्रान्तः राज्यात् निष्कासितः निष्कासितः तरंगेभ्यः अपत्रस्तः तरंगापत्रस्तः. How can we say? तरंगापत्रस्तः तरंगापत्रस्तः तः इति नास्ति तरंगापत्रस्तः एव तरंगपत्रस्तः तरंगापत्रस्तः. तरंगापत्रस्तः pushed away by the waves इति तदेव हम्म उदाहरणं किन्तु अस्मिन् श्लोकस्थपदानि भय शब्द चोरात् भीतः चोरात् भयं चोरभयं व्याघ्रात् भीतः व्याघ्रभीतः सुखातपेतः सुखापेतः तावदेव त्रीणि त्रीणि एव उदाहरण पदानि किन्तु एव तदपि यथा शब्दमञ्जर्यां see the story is this fellow Nadiminti Sarvamangala Shastri wanted to go to Kasi from Amalapuram somewhere close to Amalapuram Munganda. He wanted to go and he was stopped by Brahmarakshasa and then he gets this. Then he composes this Shabdamanjari and Samas Kusmavali together as a study elementary text. So even in Shabdamanjari, you find the same thing. Rama Shabda, then you get Shivaha, Krishnaha, Devaha, Vrikshaha, Ityeva, Madayaha. So many udaharanas he will give. Same thing. And Kerala has a different style. Every small region has a slightly different style of teaching Sanskritam, and each has its own advantages. This is very particular to Andhra. Okay. अस्तु षष्ठी तत्पुरुषसमासः महोदय वदति वा अधिकं राजपुरुषः वदतु महोदय अधिकं राजपुरुषः सेव्यस् न द्विवारं तथा किं भवति अष्टवारं भवति आदौ एव intuitively we develop understanding just by because we know a little bit of Sanskritam, so we'll figure it out by just by 8 times. Not only figure it out, we get it by hearted also. That's the idea. Adhikam द्विवारं वदतु महोदय अधिकं राजपुरुषः सेव्यः सर्वमहान्यतः पुनः सेव्यः सर्व द्वितीयवारं प्रथमं भवान् वदति वा प्रथम अहं वदामि अनन्तरं भवान् द्विवारं वदतु पङ्क्तिशः पादशः तदेव भवति भवान् वदतु सेव्यः सर्वमहान्यतः इति सेव्यः सर्वमहान्यतः अधिकं राजपुरुषः सेव्यः सर्वमहान्यतः अधिकं राजपुरुषः सेव्यः सर्वमहान्यतः अधिकं राजपुरुषः सेव्यः सर्वमहान्यतः
वृक्षमूलमुपाश्रित्य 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 जपतो देवपूजकात् जपतो देवपूजकात् जपतो देवपूजकात् वृक्षमूलमुपाश्रित्य जपतो देवपूजकात् वृक्षमूल वृक्षमूलमृपाश्रित्य जपतो देवपूजकात् वृक्षमूलमृपाश्रित्य जपतो देवपूजकात् अधिकं राजपुरुषः सेव्यः सर्वमहान् यतः वृक्षमूलमुपाश्रित्य जपतो देवपूजकात् अधिकं राजपुरुषस्येव्यः सर्वमहान्यतः वृक्षमूलमृपाश्रित्य जपतो देवपूजकात् अधिकं राजपुरुषस्येव्यः सर्वमहान्यतः वृक्षमूलमृपाश्रित्य जपतो देवपूजकात् One thing I would say is it's not the meaning, is it really telling a moral or meaning? That's not that important. The examples are in a verse form, so basically it's easier to commit to memory. That is the more, that's where the more the emphasis is. So if you're looking at the literal meaning of it and questioning, then we are going off on a wrong track basically. So adhikam लोके किं भवति लोके यस्य समीपे अधिकारः अस्ति तेषां प्रति जनाः तमेव जनाः सेव्यन्ति लोके यस्य समीपे अधिकारः अस्ति राजपुरुषः अस्ति इत्युक्ते राजपुरुषः तस्य समीपे किं भवति तस्य समीपे अधिकारः अस्ति अतः जनाः तस्य भजनं कुर्वन्ति तमेव सेव्यन्ति किन्तु कश्चित् जनः वृक्षमूलात् उपविश्य देवपूजनं करोति जपं करोति तस्य भजनं कुर्मः चेत् किमपि लाभः भवति वा इति न सामान्यतया लोके तदा एव भवति इति सः षष्ठी तत्पुरुषसमास निरूपणश्लोकं वदति अत्र राज्ञः उदाहरण राजपुरुषः इत्युक्ते राज्ञः पुरुषः राजपुरुषः इति अधिकं सेव्यः यतः सः सर्वमहान् सर्वेषां तस्मिन् ग्रामे वा राज्ये वा स एव महान् अस्ति यतः तदर्थं किन्तु वृक्षमूलम् उपाश्रित्य यः जनः देवपूजनं करोति तस्य पूजनं कोऽपि साधारणतया न करोति इति अत्र राज्ञः पुरुषः वदतु महोदय राज्ञः पुरुषः राजपुरुषः राज्ञः पुरुषः राजपुरुषः राज्ञः पुरुषः राजपुरुषः सर्वेषां महत्तरः सर्वमहान् सर्वेषां महत्तरः सर्वमहान् सर्वेषां महत्तरः सर्वमहान् वृक्षस्य मूलं वृक्षमूलम् वृक्षस्य मूलं वृक्षमूलं देव वृक्षस्य मूलं वृक्षमूलं देवस्य पूजकः देवपूजकः देवस्य पूजकः देवपूजकः देवस्य पूजकः देवपूजकः लौकिकमेव अस्ति अत्र किमपि तादृश सुभाषितम् इव नास्ति अत्र किन्तु चत्वारि पदानि सन्ति षष्ठी उदाहरण वृक्षमूलं मुपाश्रित्य खलु महोदय उपाश्रित्य इत्युक्ते अस्ति तत्र प्रायः न वृक्षमूलं मूलम् उपाश्रित्य मूलमुपाश्रित्य इति अस्ति सम्यक् उपाश्रित्य इत्युक्ते स्वीकृत्य तस्य शेल्टर् स्वीकृत्य इति तावदेव तावदेव किमपि षष्ठी सामान्यतया सर्वत्र शिवपुत्रः सर्वत्र षष्ठी एव किन्तु षष्ठी सा यत्किमपि न
कर्तुं शक्यते चेत् शेषे षष्टिः इति अस्ति. So basically, if you can't use any of the other tatpurushas, vibhaktis, typically the last resort catch-all is shashti always. So if all the special considerations, if you set aside that way, and you end up resolving to shashti. So so this shashti tatpurusha has different patterns. Okay, general association is like agastya bhrataran tatha iti ramayane sankhya ramayane agachati. Agastyasya bhrata, general association. Owner and owned relationship. Shiva dhanuhu, shivasya dhanuhu. Then as a visheshana, Vishnu Mahima, Vishnoha Mahima. Then a person or a thing and their action. Guru Upadeshaha, Guroho Upadeshaha, Guru Upadeshaha. Vasanta Agamanam, Vasantasya Agamanam. Then an object and agent upon which agent of an action upon it. Vayu Bhakshakaha, Vayoho Bhakshakaha. An object and act performed upon it. Amrutapanam, Amrutasya panam iti. Tavadeva, persons, things and their number. Putra shatam, putranam shatam iti. And this is another, these are all various cases. Essentially, Sarva Mahan, Sarvesham Mahattaraha, Sarva Mahan iti Vigrahavakshah bhavati. Tadeva, basically, all these are different types of associations are there, but in general, Shesheshashtihi, if you can't apply any of the remaining 6 of them, this is the default Shashti. Many times it comes. Tavadeva. Astu, Praveen Mahodaya, vadatu. This is little, quite a tongue twister, so we'll take a little bit of time. Okay. Sure, Mahodaya. Prasyanam. Okay, I will tell the words. Prasyanam, Ishvara Adhinam, Sthali Pakvam, Tu Manavaha, Vartmani Atapa Shushkaha Sanniti. Vartmanyatapa Shushka San iti tadeva kinchit tongue twister asti. Danashaundah katham bhavetiti. Astu. प्रयत्नं कुर्मः. प्रास्यान्नमीश्वराधीनम् ईश्वराधीनम् प्राश्यान्नमीश्वराधीनम् स्थालीपक्वन्तु मानवः स्थालीपक्वन्तु मानवः स्थालीपक्वन्तु मानवः प्रास्यान्नमीश्वराधीनं स्थालीपक्वन्तु मानवः प्राश्यान्नमीश्वराधीनं स्थालीपक्वन्तु मानवः. Let me try that once again, Mahodaya. प्राश्यान्नमीश्वराधीनं स्थालीपक्वन्तु मानवः. Okay. Vartmanyatapashushkः सन् वर्त्मन्यातपशुष्कः सन् वर्त्मन्यातपशुष्कः सन् दानशौण्डः कथं भवेत् दानशौण्डः कथं भवेत् दानशौण्डः कथं भवेत् वर्त्मन्यातपशुष्कः सन् दानशौण्डः कथं भवेत् वर्त्मन्यातपशुष्कः
सन् दानशौण्ढः कथं भवेत्? प्रास्यान्नमीश्वराधीनं स्थालीपक्वं तु मानवः वर्त्मन्यातपशुष्कः सन्दानशौण्डः कथं भवेत्। प्राश्यान्नमीश्वराधीनं स्थालीपक्वन्तु मानवः वर्त्मन्यातपशुष्कः सन् दानशौण्ढः कथं भवेत्? अत्र भावः एवमस्ति, यः जनः ईश्वराधीनम् अन्नं प्राश्य, इत्युक्ते ईश्वराधीनम् अन्नम् इत्युक्ते किं भवति? यः भिक्षाटनं करोति तस्य अन्नप्राप्तिः कथं भवेत्? ईश्वराधीनेन एव भवेत्, स्व आधीने न भवति किल। यस्य समीपे धनं नास्ति, यः जनः भिक्षाटनम् एव करोति तस्य अन्नप्राप्तिः कथं भवति? ईश्वराधीनात् एव भवति। अतः यादृशजनः ईश्वराधीने अन्नं प्राप्य प्राश्यति वा स्थाल्यां पक्वं करोति। स्थाल्यां पक्वं करोति चेत् इत्युक्ते किं? One either begs or cooks in earthen pots. He either gets, okay, he got directly cooked rice, or he somehow got some rice, not cooked rice, uncooked rice. People give donation of a fistful of regular rice also, right? Then he takes that and somewhere he goes and cooks it in a earthen pot, right? Tadrush Janaha, he roams around in the sun, scorching sun. Vartmani Atapashushkaha. Atapashushkaha is he himself is getting dried by just roaming around, asking for food, right? तादृशजनः दानशौण्ढः कथं भवेत्? How can he be a great donor? He, one who himself is a beggar, how can he be a donor? That's what he says. That's the literal meaning of the verse, right? So प्रास्यान्नमीश्वराधीनं स्थालीपक्वन्तु मानवः वर्त्मन्यातपशुष्कः सन् दानशौण्डः कथं भवेत् इति अर्थः। अत्र पदानि सप्तमी तत्पुरुष समासपदानि पश्यन्तु। वदतु महोदय। ईश्वरे अधीनम् ईश्वराधीनम् ईश्वरे आधीनम् ईश्वराधीनम् स्थाल्यां पक्वं स्थालीपक्वम् स्थाल्यां पक्वं स्थालीपक्वम् आतपे शुष्कः आतपशुष्कः आतपे शुष्कः आतपशुष्कः दाने शौण्डः दानशौण्डः दाने शौण्डः दानशौण्डः चक्रे बन्धः चक्रबन्धः चक्रे बन्धः चक्रबन्धः विद्यायां प्रवीणः विद्याप्रवीणः विद्यायां प्रवीणः विद्याप्रवीणः धारणायां पटुः धारणापटुः दा धारणायां पटुः धारणापटुः धारणपटुः एव भवति, न दीर्घं नास्ति, धारणपटुः। धारणपटुः शास्त्रे पण्डितः शास्त्रपण्डितः शास्त्रे पण्डितः शास्त्रपण्डितः शरप्रयोगे कुशलः शरप्रयोगकुशलः शरप्रयोगे कुशलः शरप्रयोगकुशलः अध्ययने चपलः अध्ययनचपलः अध्ययने चपलः अध्ययनचपलः वैद्ये निपुणः वैद्यनिपुणः वैद्ये निपुणः वैद्यनिपुणः रामे भक्तिः रामभक्तिः रामे भक्तिः रामभक्तिः आत्मनि प्रत्ययः आत्मप्रत्ययः आत्मनि प्रत्ययः आत्मप्रत्ययः आरण्ये पादपाः आरण्यपादपाः आरण्ये पादपाः आरण्यपादपाः I know we might go additional 5 minutes. That will complete the Tatpurusha. Can we stay additional 5 more minutes? One more Tatpurusha example is there.
महोदय महोदय अरण्ये पादपः रैट् अरण्ये इट्स् नाट् अरण्ये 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 अरण्यद्वयोरपि समानमेव अरण्ये आहा अरण्ये आर पादपाः अरण्ये पादपाः आरण्य द्वय so we अरण्यपादपाः last year we got this movie right कान्तारा कान्तारे पादपाः अपि वक्तुं शक्यते समानार्थः ओके क्षम्यताम् अरण्यपादप अस्तु ओके we'll last 6-7 minutes in the front so probably this will complete our tatpurusha we can take karmadharaya in the next one so भगिनी कृपया करोतु अज्ञानात् पापमाप्नोति अज्ञानात् पापमाप्नोति अज्ञानात् पापमाप्नोति पापादब्राह्मणो भवेत् पापाद ब्राह्मणो भवेत् पापाद ब्राह्मणो भवेत् दीर्घं नास्ति पापात् अब्राह्मणः पापादब्राह्म पादब्रह्मणो पापादब्राह्मणो भवेत् अज्ञानात् पापमाप्नोति पापादब्राह्मणो भवेत् अज्ञानात् पापमाप्नोति पापादब्राह्मणो भवेत् अज्ञानात् पापमाप्नोति पापादब्राह्मणो भवेत् तस्मादिच्छन्ति तत्यक्तुम् तस्मादिच्छन्ति तत्यक्तुम् तस्मादिच्छन्ति तत्यक्तुम् अभवायैव पण्डिताः अभवायैव पण्डिताः अभवायैव पण्डिताः तस्मादिच्छन्ति तत्यक्तुम् अभवायैव पण्डिताः क्षम्यतां तस्माद् क्षम्यतां mm, तस्मादिच्छन्ति तत्यक्तुमभवायैव पण्डित प्लस् आ मा भवति mm, तत्यक्तुमभवायैव पण्डिताः इति भवति तस्मादिच्छन्ति तत्यक्तुम् तत्यक्तुमा तत्यक्तुमभव ओके तत्यक्तुमभवा तत्यक्तुम् अभवायैव पण्डिताः तस्मादिच्छन्ति मभवायैव पण्डिताः अस्तु अज्ञानात् पापमाप्नोति पापादब्राह्मणो भवेत् तस्मादिच्छन्ति तत्यक्तुमभवायैव पण्डिताः अज्ञानात् पापमाप्नोति पापादब्राह्मणो ब्राह्मणो भवेत् पापादब्राह्मणो भवेत् सम्यक् एव पा ओके अज्ञानात् पापमाप्नोति पापादब्राह्मणो भवेत् तस्मादिच्छन्ति तत्यक्तुमभवायैव पण्डिताः अज्ञानात् पापमाप्नोति पापादब्राह्मणो भवेत् तस्मादिच्छन्ति तत्यक्तुमभवायैव पण्डिताः अज्ञानात् पुरुषः पापम् आप्नोति पापात् अब्राह्मणः भवति अतः पंडिताः तस्मात् तत् त्यक्तुं तत् इत्युक्ते अज्ञानं त्यक्तुं पापं त्यक्तुम् इच्छन्ति अज्ञानं त्यक्तुम् इच्छन्ति किमर्थम् अभवाय एव अभवाय इत्युक्ते मोक्षार्थं यत्र भवः भवः इत्युक्ते जन्म अभवः इत्युक्ते अभव इत्युक्ते यत्र जन्मः नास्ति मोक्षः मोक्षार्थं पंडिताः ज्ञानमिच्छन्ति किमर्थम् अज्ञानात् पापं भवति पापात् आत्मसाक्षात्कारं न भवति अतः ब्राह्मणः भवितुं न शक्यते अतः पंडिताः पापम् अज्ञानं त्यक्तुमिच्छन्ति ज्ञानार्जनार्थमेव जीवन्ते किमर्थं पंडिताः ज्ञानम् इच्छन्ति ज्ञानात् पापकर्म न भवति
पापं न आचरन्ति। सम्यक् युक्तायुक्तविचक्षणाज्ञानः अस्ति चेत् पापकर्मान् न आचरन्ति। किमर्थम्? तेन मोक्षः सिद्ध्यति, अभवः सिद्ध्यति इति। अत्र अवगतं पदाः अवगतम्। अज्ञानात् पापम् आप्नोति, पापात् अब्राह्मणः भवेत्, तस्मात् इच्छन्ति तत् त्यक्तुम् अभवाय एव पंडिताः इति पदच्छेदः। अवगतम्? इदानीं पश्यामः। न ज्ञानम् अज्ञानं, न ज्ञानम् अज्ञानं, न न ब्राह्मण। ब्राह्मण वदतु न भव। न ब्राह्मणः अब्राह्मणः, न भवः अभवः, न पवित्रम् अपवित्रम्, न विद्या अविद्या, न आत्मा अनात्मा, न आवश्यकम् अनावश्यकम्, न मेथ्यम्। इज इट मेथ्यम् महोदय? मेथ्यं, मेथ्यं। न मेथ्यम् अमेथ्यम्। I don't know मेथ्यम् meaning. मेथ्यं means holy, पवित्रं मेथ्यं समानं। न मोघम् अमोघम्, न शान्तिः अशान्तिः, न न सामान्यं, न सामान्यम् असामान्यम्, न न साधारणम् असाधारणम्, न चञ्चलम् अचञ्चलम्, न स्थिरम् अस्थिरम्, न शक्तिः अशक्तिः। तावदेव। So these are like opposite words. Antonyms, right? Yeah. So you can easily add anything nai. So because if you add nai to it, basically you can easily create an antonym of that. Okay, so that is the idea. So this is also part of Tatpurusha only. Okay. अज्ञानात् पापमाप्नोति, पापाद ब्राह्मणो भवेत्, तस्मादिच्छन्ति तत् त्यक्तुम् अभवाय एव पंडिताः इति उदाहरणश्लोकम्। So all the antonym words like the comes under Saptami. No, Saptami na, Kshimyata, Naitatpurusha. Wrong title. Oh, okay. Naitatpurusha. And so basically copy paste problem. Okay. Saptami, it's already done. Yeah, Saptami is correct. done. Yeah, this is sorry. This is on Naitatpurusha samasa. Okay, so Naitatpurusha. So Tavadeva Ashta. So if you were to go back to first and foremost, now we can understand much more clearly. Okay, Tatpurushah Ashtavidha Bhut Prathamadi Naikrutairbhedaihi Uttarapadajanitartha Mukshastatre Panditaikshatha. So 8 example slokas are given. Okay, so the next big classification among samasas will be like Karmadharaya. Karmadharaya, we will take it up again. So if you are to see the big picture, this is the big picture. 8 examples for Tatpurusha. Karmadharaya 7 verses. Dvigu 2 verses. Bahuvrihi is again 7. Avyayibhava 2. Dvandva 2. Aluk Gati Nitya Asamarthak Krudadi. This is completes the all the. So by learning about 30 plus verses, you kind of mastered most of the samasa classifications. That's the idea. So we completed. It's very tough to in the chant, Mahodaya, actually. But if we practice, we'll get it. Yeah. I mean, our kids can do entire Bhagavad Gita. Come on. How correct, difficult is this one? This is no excuse. Correct. I think this is very good.